प्रजापतय प्रजापतिने नारायण द्वादशादित्या रुद्रावसवः सर्वाणि च चन्द्रांसि नारायणे प्रलीयन्ते नारायणे प्रवर्तन्ते एतद् ऋग्वेदे शिरोयोगीते ॐ अदमित्यो नारायणः ब्रह्मा नारायणः कालश्च नारायणः विशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः चक्रश्च नारायणः या वा पृथिव्यौ च नारायणः नारायण एवेदं सर्वं यद्भूतं यच्चरव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातदेव शुद्धो देव एको नारायणः अद्वितीयोऽस्ति कच्चित् स विष्णुरेव तविष्णुरेव भवति ॐ इत्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेति परिष्टात् ॐ इत्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो वै नारायणस्याष्टाक्षरं पदमध्येति अनुपद्रुवः सर्वमायुरेति इन्दरे प्राजापत्यं रायस्पोषं कौमद्य ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद पच्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकदा समवरद्दते तदोमदे यदुक्तामुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं पुरं पुण्डरीकं विज्ञानगरं